उपशास्त्री कक्षायां कृते पुनश्च वैयाकरण सिद्धांत कौमुद्याः कः कर्ता कदा कुत्र च तस्य जन्म के ग्रंथाश्च तेन रचिताः इति समाधेया। सिद्धांत कौमुदी ग्रंथस्य समाचलोचनम् अस्य ग्रंथस्य रचयिता महानुभावः श्री भट्टोजी दीक्षितः विद्यते। महानुभावः महाराष्ट्रीय ब्राह्मणः आसीत्। अस्य पितॄणां श्री लक्ष्मीधर दीक्षितः आसीत्। अस्य कनिष्ठः भ्राता श्रीरंगोजी भट्टः आसीत्। अत्र तथा लक्ष्मीधर दीक्षितः एकपक्षः, रंगोजी भट्टः तस्य पुत्रः कुंडभट्टः, लक्ष्मीधर दीक्षितस्य द्वितीयः पुत्रः भट्टोजी दीक्षितः, तस्य पुत्रः भानुदीक्षितः, तस्य पुत्रः हरिदीक्षितः इति। अतः तु प्रौढ़मनोरमा ग्रंथः खंडनकृत पंडित जगन्नाथ मतानुसारेण भट्टोजीतस्य व्याकरणशास्त्रस्य गुरुः नृसिंहपुत्रः शेखरकृष्णोऽति विशिष्टः। सो शेखरकृष्णः प्रक्रियाकौमुद्याः प्रकाशटीकायाः कर्ता आसीत्। तं शेखरकृष्णं भट्टोजीदीक्षितः शब्दकौस्तुभग्रन्थे स्वगुरुपदेन व्याधार। भट्टोजी दीक्षितस्य कालविषये मैमत्यं वर्तते विदुषाम्। तत्र डॉक्टर बेलवलकर मतानुसारेण भट्टोजी दीक्षितस्य कालः सन 1650 विक्रमः आसीत्। तथा 1657 1707 विक्रमाब्द पर्यन्तं भवितुमर्हति। तथा च अन्येषां विदुषां मतानुसारेण अस्य महानुभावस्य कालः 1637 विक्रमाब्दो भवितुमर्हति। परन्तु शेखरकृष्ण प्रणीत प्रक्रिया कौमुदी प्रकाशव्याख्यायाः उद्धृतः 1514 विक्रमाब्दस्यैको हस्तलेखः पुनानगरस्य भण्डारकर ओरिएंटल रिसर्च इंस्टीट्यूट संस्थायाः संग्रहालये समुपलभ्यते। लंदन नगरस्य इंडिया ऑफिस ग्रंथालये
विठल प्रणीत प्रक्रिया प्रसाद टीकाया एको हस्तलेखा समुपलभ्यते। जैसे लिपि काल 1536 विक्रमाब्दो वर्तते। विठलेन व्याकरणशास्त्रं श्रीकृष्णसूनो विश्वेश्वरात् दधितम्। अतः तस्मिन् काले श्रीकृष्णः स्वर्गतः आसीत् इत्यनुमीयते। संभवतः 1525 विक्रमाब्दे सो अभविष्यत्। श्रीकृष्णस्य स्वर्गवासकालः 1525 विक्रमाब्द मनुसृत्य भट्टोजी दीक्षितस्य कालः षोडश विक्रम शतकस्य प्रथम दशतो मंतव्य इति ज्योतिषमीमांसको व्याधार। भट्टोजी दीक्षितस्य प्रमुखो ग्रन्थः शब्दकौस्तुभोऽस्ति। अयं ग्रन्थः पाणिनेयरष्टकस्य सूत्रक्रमानुसारिणी व्याख्या। प्राचीन व्याकरण शिक्षण पद्धति क्रम अनुसृत्य विहिता भट्टो दीक्षितेन। अयं ग्रन्थः वैयाकरण सिद्धांत कौमुदी निर्माणात् पूर्वं निर्मित इत्यत्र तस्यैव प्रमाणमुपलभ्यते। यथा इत्थं लौकिक शब्दानां दिङ्मात्रमिह दर्शितं विस्तरस्य यथाशास्त्रं दर्शितः शब्दकौस्तुभे इति। अयं श्लोकः वैयाकरण सिद्धांत कौमुद्यामुत्तर कृदन्तान्ते पठतः। अतो ज्ञायते यत् भट्टोजी दीक्षितः सम्पूर्णे पाणिनीयाष्टके शब्दकौस्तुभ नामकं व्याख्यानं व्यधादीत्, किन्तु सम्प्रत्यल्पांशे एवोपलभ्यते एव। अतो भट्टोजी दीक्षितः चतुष्शास्त्रज्ञः स्वरवैदिक प्रक्रियासु साकलशाखाया सर्वत्रोदाहरण प्रदर्शनात्। साकलशाखाध्यायी लोकश्रुत्यायं काचिकाकृतः शिक्ष्योप्यासीदिति विज्ञायते। अयं शंकरमतानुयायी समवर्तत। तस्मादेव माध्वमतखण्डनाय अद्वैत तत्त्वकौस्तुभारण्यः इत्याख्यो ग्रन्थो अनेन प्रणीतः। अद्वैत तत्त्वकौस्तुभारण्यः इति आख्यो ग्रंथ अनेन प्रणीतः। शब्दकौस्तुभे सूक्तं तथा श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणम्। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणम्। अतः प्रतीयते यत् भट्टोजी इत्यादि बहुवचनान्तानामेकत्वेन प्रयोगात् नर्मदोत्तर दिशीयोऽयं भट्टोजी दीक्षितः काश्यामुवासीत्यपि निश्चीयते। एतस्य प्रधानः शिक्षकः भरद्वाज आचार्यः कश्चन दाक्षिणात्य ब्राह्मणः आसीत्। जनमत सिद्धांत कौमुदी लघु सिद्धांत कौमुदी चेत् ग्रन्थद्वयं विरचितम्। भट्टोजी दीक्षितस्य सर्वोत्तमा कृतिरस्ति शब्दकौस्तुभः। तत्र महाभाष्यकारस्य पतञ्जलेः व्याख्यानमाश्रित्य व्याकरणतत्त्वानि विवृतानि अस्ति। यद्यप्यस्य सर्वांशो नोपलभ्यते तथापि यावानंशो लब्धस्तमवलोक्य तस्य व्याकरणदर्शने कियती सूक्ष्मा दृष्टिरासीत् इति स्पष्टं प्रतीयते। द्वितीयाकृति वैयाकरण सिद्धांत कौमुदी वर्तते। अस्मिन् ग्रन्थे पाणिनिकात्यायन पतञ्जलीनां सर्वविधानि मतानि व्यालोड्य वामनजयादित्यस्य कृष्णादि प्राचीनमतानि च सम्यक् समालोचयन् वैयाकरणसिद्धान्ततत्त्वानि महता संरम्भेन व्याख्यातानि। अस्मिन् ग्रन्थे अर्थात् वैयाकरण सिद्धांत कौमुदी ग्रंथे मंगलाचरण यथा मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरण सिद्धांत कौमुदीयं विरच्यते। अतो भट्टोजी दीक्षितेन बहवो ग्रंथा विरचितास्तेऽख्येते सम्प्रत्युपलभ्यते। यथा शब्दकौस्तुभः, वैयाकरण सिद्धांत कौमुदी, प्रौढ़मनोरमा, वैयाकरण भूषण कारिका, वेदभाष्यसारः,
अशोच प्रकरणम कालनिर्णय हेमाद्रिसार चतुर्विंशति मत व्याख्या आचारखंड संस्कारखंड प्रायश्चित्तकांड श्राद्धकांड तिथिनिर्णय प्रवर निर्णय दायभाग तत्र तंत्र सिद्धांत दीपिका तंत्र सिद्धांत दीपिका त्रिस्थली सेतु तैत्रीय संध्या भाष्यम तथा अमरकोश टीका इति पुनः